अथ चतुर्थस्कन्धः प्रथमोऽध्यायः। मैत्रेय उवाच मनोस्तु शतरूपायां तिस्रः कन्याश्च जज्ञिरे आकूतिर्देवहूतिश्च प्रसूतिरिति विश्रुताः। आकूतिं रुचये प्रादाद् अपि भ्रातृमतिं नृपः पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः। प्रजापतिः स भगवान् रुचिस्तस्यामजीजनत् मिथुनं ब्रह्मवर्चस्वी परमेण समाधिना। यस्तयोः पुरुषः साक्षात् विष्णुर्यज्ञस्वरूपधृक् या स्त्री सा दक्षिणाभूते दंशभूतानपायनी। आनिन्ये स्वगृहं पुत्र्याः पुत्रं विततरोचषं स्वायम्भुवो मुदा युक्तो रुचिर्जग्राह दक्षिणां। तां कामयानां भगवान् उवाह यदुषां पतिः तुष्टायां तोषमापन्नो जनयद्वादशात्मजान्। तोषः प्रतोषः सन्तोषो भद्रः शान्तिरिडस्पतिः इदमः कविर्विभुः सन्नः सुदेवो रोचनोद्विषट्। तुषिता नाम ते देवा आसन् स्वायम्भुवान्तरे मरीचि मिश्रा ऋषयो यज्ञः सुरगणेश्वरः प्रियव्रतोत्तानपादौ मनुपुत्रौ महौजसौ तत्पुत्रपौत्रनप्त्रीणाम् अनुवृत्तं तदन्तरं देवहूतिमदात्तात कर्दमायात्मजां मनुः तत्सम्बन्धिश्रुतप्रायं भवता गदतो मम दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः प्रायच्छद्यत्कृतः सर्गस्त्रिलोक्यां विततो महान्। याः कर्दमसुतः प्रोक्ता नवब्रह्मर्षिपत्नयः तासां प्रसूति प्रसवं प्रोच्यमानं निबोध मे। पत्नी मरीचेस्तु कला शुशुवे कर्दमात्मजा कश्यपं पूर्णिमानं च ययोरापूरितं जगत् पूर्णिमासूतविरजं विश्वगं च परन्तप। देवकुल्यं हरे पाद शौचाद्या भूत्सरिद्दिवः अत्रेः पत्न्यनसूयात्रीन् जज्ञे सुयशः सुतान् दत्तं दुर्वाससं सोमम् आत्मेश ब्रह्मसम्भवान्। विदुर उवाच अत्रे गृहे सुरश्रेष्ठाः स्थित्युत्पत्त्यन्तहेतवः कञ्चिच्चिकीर्षवो जाता एतदाख्याहि मे गुरो। मैत्रेय उवाच ब्रह्मणा नोदितः सृष्टा वर्तृब्रह्मविदां वरः सह पत्न्या यया वृक्षं कुलाद्रिं तपसि स्थितः तस्मिन् प्रसूनस्तवक पलाशाशोककानने पार्भिः स्रवद्भिरुद्घुष्टे निर्विन्ध्यायाः समन्ततः। प्राणायामेन संयम्य मनोवर्षशतं मुनिः अतिष्ठदेकपादेन निर्द्वन्द्वो निलभोजनः। शरणं तं प्रपद्येऽहं य एव जगदीश्वरः प्रजामात्मसमां मह्यं प्रयच्छत्विति चिन्तयन् तप्यमानं त्रिभुवनं प्राणायामेधसाग्निना। निर्गतेन मुनिर्मूर्ध्नः समीक्ष्य प्रभवस्त्रयः अप्सरो मुनिगन्धर्व सिद्धविद्याधरोरगैः वितायमान यशसस् तदाश्रमपदं ययुः तत्प्रादुर्भावसंयोग विद्योतितमना मुनिः। उत्तिष्ठन्नेकपादेन ददर्श विबुधर्षभान् प्रणम्य दण्डवद्भूमा उपतस्थिर्हणाञ्जलिः। वृषहंस सुपर्णस्थान् स्वहि स्वैश्चिन्नश्च चिन्नितान् कृपावलोकेन हसवद् वदनेनोपलम्भितान्। तद्रोचषा प्रतिहते निमील्य मुनिरक्षिणी चेतस्तत्प्रवणं युञ्जन् नस्तावित्सहताञ्जलिः। श्लक्ष्णया सूक्तया वाचा सर्वलोकगरीयसः अत्रिः उवाच विश्वोद्भवस्थितिलयेषु विभज्यमानैर्मायागुणैरनुयुगं विगृहीतदेहाः ते ब्रह्म विष्णुगिरीशाः प्रणतोऽस्म्यहं वस्तेभ्यः क एव भवतां मह्योपहूतः एको मयेह भगवान् विबुधः प्रभानश्चित्तीकृतः प्रजननाय कथं नु यूयम् अत्रागतास्तनुभृतां मनसोऽपि दूरा ब्रूत प्रसीदत महानिह विस्मयो मे। मैत्रेय उवाच इति तस्य वचः श्रुत्वा त्रयस्ते विबुधर्षभाः प्रत्याहुश्लक्ष्णया वाचा रहस्य तमृषिं प्रभो। देवा ऊचुः यथा कृतस्ते सङ्कल्पो भाव्यं तेनैव नान्यथा सत्सङ्कल्पस्य ते ब्रह्मन् यद्वै ध्यायति ते वयम् अथास्मदंशभूतास्ते आत्मजा लोकविश्रुताः भवितारोङ्गभद्रं ते विस्रप्स्यन्ति च ते यशः। एवं कामवरं दत्त्वा प्रतिजग्मुः सुरेश्वराः सभाजितास्तयोः सम्यग् दम्पत्योर्मिषतोस्ततः। सोमो भूद्ब्रह्मणोंशेन दत्तो विष्णोस्तु योगवित् दुर्वासाः शङ्करशांशो निबोधाङ्गिरसः प्रजाः श्रद्धा त्वङ्गिरसः पत्नी चतस्रो सूतकन्यकाः श्रीवाली कुहूराका चतुर्थ्यनुमतिस्तथा।
तत्पुत्रावपरावास्तां ख्यातौ स्वारोचषेन्तरे उतथ्यो भगवान् साक्षात् ब्रह्मिष्ठश्च बृहस्पतिः पुलस्त्योजनयत्पत्न्याम् अगस्त्यं च हविर्भुवि सौन्यजन्मनि दह्नाग्निर्विश्रवाश्च महातपाः तस्य यक्षपतिर्देवः कुबेरस्त्विडविडासुतः रावणः कुम्भकर्णश्च तथान्यश्यां विभीषणः पुलहस्य गतिर्भार्या त्रीनसूत सतीसुतान् कर्मश्रेष्ठं वरीयांसं सहिष्णुं च महामते क्रतोरपि क्रिया भार्या वालखिल्यानसूयत ऋषीन् 60 ज्वलतो ब्रह्मतेजसा ऊर्जायां जगिरे पुत्र वसिष्ठस्य परं तप चित्रकेतु प्रधानास्ते 7 ब्रह्मर्षयो मलाः चित्रकेतुः सुरोचिश्च विरजामित्र एव च उल्बणो वसुभृद्यानो द्युमान् शक्त्यादयो परे चित्तिस्त्वथर्वणः पत्नी लेभे पुत्रं धृतव्रतं तद्ध्यञ्चमश्वशिरसं भृगोर्वंशं निबोध मे भृगुख्यात्यां महाभागः पत्न्यां पुत्रा न जीजनत् धातारं च विधातारं श्रियं च भगवत्पराम् आयतिं नियतिं चैव सुते मेरुस्तयोरदात् ताभ्यां तयोरभवतां मृकण्डः प्राण एव च मार्कण्डेयो मृकण्डस्य प्राणाद्वेदशिरा मुनिः कविश्च भार्गवो यस्य भगवानुशनासुतः त एते मुनयः क्षत्तर्लोकान् सर्गैरभावयन् एष कर्दमदौहित्र सन्तानः कथितस्तव शृण्वतः श्रद्धदानस्य सद्यः पापहरः परः प्रसूतिं मानवीं दक्ष उपयेमे यजात्मजः तस्यां ससर्ज दुहित्रीः 16 त्रयोदशादाद्धर्माय तथैकामग्नये विभुः पितृभ्य एकां युक्तेभ्यो भवायैकां भवच्छिदे श्रद्धा मैत्रीदया शान्तिः तुष्टे पुष्टे क्रियोन्नतिः बुद्धिर्मेधातितिक्षार्हिन् मूर्तिर्धर्मस्य पत्नयः श्रद्धा सूतशुभं मैत्री प्रसादमभयं दया शान्तिः सुखं बुधं तुष्टिः स्वयं पुष्टिरसूयत योगं क्रियोन्नतिर्दर्पम् अर्थं बुद्धिरसूयत मेधा स्मृतिं तितिक्षा तु क्षेमं रिहि प्रश्रयं सुतं मूर्तिः सर्वगुणोत्पत्तिर्नरनारायणावृषि ययोर्जन्मन्यदो विश्वम् अभ्यनन्दत्सु निर्वृतं मनांसि ककुभो वाताः प्रसेदुः सरितोद्रयः दिव्यवाद्यन्ततूर्याणि पेतुः कुसुमवृष्टयः मुनियस्तुष्टुवुस्तुष्टा जगुर्गन्धर्वकिन्नराः नृत्यन्ति स्म श्रियो दिव्य आसीत् परममङ्गलं देवा ब्रह्मादयः सर्वे उपतस्थुरभिष्टवैः देवा ऊचुः यो मायया विरचितं निजयात्मनीदं खेरूपभेदमिव तत्प्रतिचक्षणाय एतेन धर्मसदने ऋषिमूर्तिनाद्य प्रादुश्चकार पुरुषाय नमः परस्मै सोऽयं स्थितिव्यतिकरोपशमाय सृष्टान् सत्त्वेन नः सुरगणाननुमेय तत्त्वः दृश्यादभ्रकरुणेन विलोकनेन यच्छ्रीनिकेतममलं क्षिपतारविन्दम् एवं सुरगणैस्तात भगवन्तावभिष्टुतौ लब्धावलोकर्ययतुर् अर्चितौ गन्धमादनं ताविमौ वै भगवतो हरिरंशाविहागतौ भारव्ययाय च भुवः कृष्णौ यदु कुरुद्वहौ स्वाहाभिमानिनश्चाग्ने रात्मजास्त्री न जीजनत् पावकं पवमानं च शुचिं च हुतभोजनं तेभ्योऽग्नयः समभवन् 44 च त एवैकोनपञ्चाशत् साकं पितृपितामहैः वैतानिके कर्मणीयन् नामभिः ब्रह्मवादिभिः आग्नेय इष्टयो यज्ञे निरूप्यन्तेऽग्नयस्तुते अग्निष्वात्ता बर्हिषदः सौम्याः पितराज्यपाः साग्नयो नग्नयस्तेषां पत्नी दाक्षायणी स्वधा तेभ्यो ददार कन्ये 2 वयूनां धारिणीं स्वधा उभे ते ब्रह्मवादिन्यौ ज्ञानविज्ञानपारगे भवस्य पत्नी तु सती भवं देवमनुव्रता आत्मनः सदृशं पुत्रं न लेभे गुणशीलतः पितर्य प्रतिरूपे स्वे भवाया नागसेरुषा अप्रौढैवात्मनात्मान मजाहाद्योगसंयुता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 4th स्कन्धे विदुरमैत्रेय संवादे 1मोऽध्यायः। श्रीकृष्णार्पणमस्तु।